वरिष्ठाय श्रीवराय नमो नमः। प्रह्लादवरदायैव प्रत्यक्षवरदाय च परात्परपरेशाय पवित्राय पिनाकिने पावनाय प्रसन्नाय पाशिने पापहारिणे पुरुष्टुताय पुण्याय पुरुहूताय ते नमः। तत्पुरुषाय तथ्याय पुराणपुरुषाय च पुरोधसे पूर्वजाय पुष्कराक्षाय ते नमः। पुष्पहासाय हासाय महाहासाय शार्ङ्गिणे सिंहाय सिंहराजाय जगद्वश्याय ते नमः। अट्टहासाय रोषाय जलवासाय ते नमः। भूतावासाय भासाय श्रीनिवासाय खड्गिने खड्गजिह्वाय सिंहाय खड्गवासाय ते नमः।